श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 3उत्तरशततमः सर्गः। लक्ष्मणेन तु तद्वाक्यम् उक्तं श्रुत्वा स राघवः सन्दधे परवीरघ्नः धनुरादाय वीर्यवान्। रावणाय शरान् घोरान् विससर्ज च मुमुखे अथान्यं रथमारुह्य रावणो राक्षसाधिपः अभ्यद्रवत काकुत्स्थं स्वर्भानुरिव भास्करम्। दशग्रीवो रथस्थस्तु रामं वज्रोपमैः शरैः आजघान महाघोरैः धाराभिरिवतो यदः। दीप्तपावकसङ्काशैः शरैः काञ्चनभूषणैः निर्बिभेदरणे रामः दशग्रीवं समाहितम्। भूमौ स्थितस्य रामस्य रथस्तस्य च रक्षसः न समं युद्धमित्याहुः देवगन्धर्वदानवाः। ततः काञ्चनचित्राङ्गः किङ्किणीशतभूषितः तरुणादित्यसङ्काशः वैडूर्यमयकूबरः सदस्वैः काञ्चनापीडैः युक्तश्वेतप्रकीर्णकैः हरिभिः सूर्यसङ्काशैः हेमजालविभूषितैः रुक्मवेणुध्वजः श्रीमान् देवराजरथो वरः देवराजेन सन्दिष्टः रथम् आरुह्य मातलिः अभ्यवर्तत काकुत्स्थम् अवतीर्य त्रिविष्टपात्। अब्रवीच्च तदा रामं सप्रतोदो रथे स्थितः प्राञ्जलिर्मातलिर्वाक्यं सहस्राक्षस्य सारथिः। सहस्राक्षेण काकुत्स्थ रथोऽयं विजयायते दत्तस्तव महासत्त्व श्रीमन् शत्रुनिबर्हणा। इदमैन्द्रं महच्चापं कवचं चाग्निसन्निभं शराश्चादित्यसङ्काशाः शक्तिश्च विमलाशिता। आरुह्येमं रथं वीर राक्षसं जहि रावणं मया सारथिना राजन् महेन्द्र इव दानवान्। इत्युक्तः सम्परिक्रम्य रथं समभिवाद्य च आरुरोह तदा रामः लोकान् लक्ष्म्या विराजयन्। तद्बभूवाद्भुतं युद्धं तुमुलं रोमहर्षणं रामस्य च महाबाहो रावणस्य च रक्षसः। स गान्धर्वेण गान्धर्वं दैवं दैवेन राघवः अस्त्रं राक्षसराजस्य जघान परमास्त्रवित्। अस्त्रं तु परमं घोरं राक्षसं राक्षसाधिपः ससर्ज परमक्रुद्धः पुनरेव निशाचरः। ते रावणधनुर्मुक्ताः शराः काञ्चनभूषणाः अभ्यवर्तन्त काकुत्स्थं सर्पा भूत्वा महाविशाः।
ते दीप्तवदना दीप्तं वमन्तोज्ज्वलनं मुखैः राममेवाभ्यवर्तन्त व्यादितास्या भयानकाः तैर्वासुकिसमस्पर्शैः दीप्तभोगैर्महाविषैः दिशश्च सन्तताः सर्वाः प्रदिशश्च समावृताः तान् दृष्ट्वा पन्नगान् रामः समापतत आहवे अस्त्रं गारुत्मतं घोरं प्रादुश्चक्रे भयावहम् ते राघवशरा मुक्ताः रुक्मपुङ्खाः शिखिप्रभाः सुपर्णाः काञ्चना भूत्वा विचेरुः सर्पशत्रवः ते तान् सर्वान् शरान् जघ्नुः सर्परूपान् महाजवान् सुपर्णरूपा रामस्य विशिखाः कामरूपिणः अस्त्रे प्रतिहते क्रुद्धः रावणो राक्षसाधिपः अभ्यवर्षत् तदा रामं घोराभिः शरवृष्टिभिः ततः शरसहस्रेण रामम् अक्लिष्टकारिणम् अर्दयित्वा शरौघेण मातलिं प्रत्यविध्यत चिच्छेदकेतुम् उद्दिश्य शरेणैकेन रावणः पातयित्वा रथोपस्थे रथात् केतुं च काञ्चनम् ऐन्द्रानपि जघानाश्वान् शरजालेन रावणः तं दृष्ट्वा सुमहत्कर्म रावणस्य दुरात्मनः विषेदुर्देवगन्धर्वाः दानवाश्चारणैः सह रामम् आर्तं तदा दृष्ट्वा सिद्धाश्च परमर्षयः व्यथिता वानरेन्द्राश्च बभूवुः सविभीषणाः रामचन्द्रमसं दृष्ट्वा ग्रस्तं रावणराहुणा प्राजापत्यं च नक्षत्रं रोहिणीं शशिनः प्रियाम् समाक्रम्य बुधस्तस्थौ प्रजानाम् अशुभावहः स धूमपरिवृत्तोर्मिः प्रज्वलन्निव सागरः उत्पपात तदा क्रुद्धः स्पृशन्निव दिवाकरम् शस्त्रवर्णः सुपरुषः मन्दरश्मिर्दिवाकरः अदृश्यत कबन्धाङ्कः संसक्तो धूमकेतुना कोसलानां च नक्षत्रं व्यक्तमिन्द्राग्निदैवतम् आक्रम्याङ्गारकस्तस्थौ विशाखामपि चाम्बरे दशास्यो विंशतिभुजः प्रगृहीतशरासनः अदृश्यत दशग्रीवः मैनाक इव पर्वतः निरस्यमानो रामस्तु दशग्रीवेण रक्षसा नाशक्नोत् अभिसन्धातुं सायकान् रणमूर्धनि स कृत्वा भ्रुकुटीं क्रुद्धः किञ्चित् संरक्तलोचनः जगाम सुमहाक्रोधं निर्दहन्निव चक्षुषा इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 3 उत्तरशततमः सर्गः।